येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तर्हि कियत् पर्यन्तम् अभवत् अस्माकं नगोपवनादिभ्यः पृष्ठादिभ्यश्च अभवत् एतदपि अभवत् एतत् सर्वम् अभवत् यास्कादिभ्यो गोत्रः अत्रिभृगुवसिष्ठ बहुवचनप्राच्य भरतेषु अस्तु न गोपवनादिभ्यः इति सूत्रपर्यन्तम् अभवत् अस्माकं रैट् तर्हि तत्र किं सूत्रमस्ति तिक कितवादिभ्यो द्वन्द्वे इति सूत्रम् तिक कितवादिभ्यो द्वन्द्वे तत्र किमस्ति येभ्यः गोत्रप्रत्ययस्य बहुत्वे लुक् स्यात् येभ्यः गोत्रप्रत्ययस्य बहुत्वे लुक् स्यात् द्वन्द्वे इति अस्ति तिक कितव इति तिकशब्दः कितवशब्दः तत्र किं भवति इति उक्तं तत्र पश्यामः तिक कितवादिभ्यः द्वन्द्वे गोत्रे इति अनुवर्तते लुक् इति अनुवर्तते लुक् लोपविधायकं सूत्रमेतत् लुक् लोपः बहुषु यथा तत् प्रकरणं तदेव चलति यत्र बहुत्वविवक्षा भवति तत्र बहुत्वविवक्षायां लुक् लोपः भवति गोत्रापत्यप्रत्ययस्य लुक् लोपः भवति इति प्रकरणम् अनुवर्तते तत् प्रकरणम् अनुवर्तते द्वन्द्वे इति तर्हि अर्थात् किं किम् अस्ति तत्र सूत्रार्थः अस्ति सूत्रार्थः अयमस्ति येभ्यः तिककितवादिभ्यः तत्र किं भवति तत्र एवं तत्र किं भवति बहुत्वे लुक् स्यात् द्वन्द्वे द्वन्द्वसमासः यत्र भवति तत्र द्वन्द्वसमासे तिककितव इति यत्र द्वन्द्वसमासः भवति तिककितवाः इति भवति तिककितवाः तिकश्च कितवश्च तिककितवाः इति तर्हि तेषां यत्र बहुवचनं भवति गोत्रापत्य बहुवचनं भवति तत्र गोत्रापत्यार्थे यः प्रत्ययः भवति तस्य प्रत्ययस्य लोपः भवति बहुवचनविवक्षायाम् इत्यर्थः तदेव तत्र वदति पश्यतु गोत्रप्रत्ययस्य बहुत्वे लुक् स्यात् द्वन्द्वे इति अस्ति तत्र पश्यतु तैकायनश्च कैतवायनश्च किं किमस्ति तैकायनश्च कैतवायनश्च तैकायनः इति तिक इति शब्दात् गोत्रापत्यार्थे तिक इति शब्दात् गोत्रापत्यार्थे किं भवति तत्र तैकायन इति रूपं भवति एवं कितव शब्दात् कैतवायन इति शब्दः भवति गोत्रापत्यार्थे तर्हि तिकश्च किं वदामः एकवारं पश्यतु तिक तैकायनश्च कैतवायनश्च तत्र तिकादिभ्यः फिञ् इति तत्र फिञ् प्रत्ययः भवति बहुवचनविवक्षायां तस्य लुक् लोपः भवति तर्हि किं भवति तिक कितवाः इति रूपं भवति तत्र तिक बहुवचने तु आयन न भवति तैकायनश्च कैतवायनश्च तैकायनयः इति अस्ति
तिकादिभ्यो किं भवति तत्र एकवारं पुनः पश्यामः द्वन्द्वसमासः चार्थे द्वन्द्वः तैकायनयः तैकायनयः इति अस्ति न तैकायनयः कैतवायनयः चेति कैतवायनं चेति तत्र द्वन्द्वं दर्शयति तत्र पदद्वयादपि फिन् प्रत्ययः भवितुमर्हति द्वन्द्वे सति सप्तमी निर्देशात् पदद्वयादपि फिन् प्रत्ययः तस्य फिन् प्रत्ययस्य लुक् लोपः भवति तैकायनयः इति कथं भवति तैकायनि पश्यतु एकवचनं किमस्ति तैकायनि फिन् प्रत्ययः भवति चेत् तैकायनि इति शब्दः तस्य बहुवचनं किं भवति मुनिः मुनिमुनयः इव किञ्चित् क्लिष्ट उच्चारणम् अस्ति तैकायनयः इति रूपं भवति तैकायनि तैकायनयः इति एकवचनं द्विवचनं बहुवचनम् एवमेवं कैतवायनिः कैतवायनयः इति बहुवचनं कैतवायनयः इति बहुवचनं मुनयः इव तर्हि एतौ द्वौ मिलित्वा द्वन्द्वसमासः किं तैकायनयश्च कैतवायनयश्च इति द्वन्द्वसमासः तर्हि एवं द्वन्द्वसमासः भवति चेत् किं भवति बहुत्वविवक्षायां पूर्वोक्तफिञ् प्रत्ययस्य लुक् लोपः भवति चेत् प्रतिगच्छति सर्वं किं भवति तिककितव इति भवति तिककितव तर्हि तिककितव प्लस् जस् अस् तिककितवाः इति रूपं लुक् लोपः भवति फिञ् प्रत्ययस्य अनेन सूत्रेण लुक् लोपः भवति तिककितव इति भवति तिककितव इति तिककितवाः अवगतम् इति मन्ये अग्रे गच्छामः तिकादिभ्यः फिञ् इति अस्ति तत्र वस्तुतः तिक कितव शब्दात् फिञ् प्रत्ययः भूत्वा तस्य आयन आदेशः भूत्वा तिकायनि इति रूपं भवति तैकायनि इति रूपं भवति तर्हि तैकायनि इति फिञ् प्रत्ययः फिञ् प्रत्ययस्य लुक् लोपः भवति चेत् निमित्तापाये नैमित्तिकस्यापि अपायः किम् आदिवृद्धि इत्यादिकं निर्गच्छति तर्हि तिककितवाः इति तत्र उपकादिभ्यो अन्यतरस्याम् अद्वन्द्वे इति अग्रिमं सूत्रम् उपकादिभ्यो अन्यतरस्याम् अद्वन्द्वे इति अस्ति उपकादिभ्यः अन्यतरस्याम् अद्वन्द्वे इति त्रिपदं सूत्रम् उपकादिभ्यः अन्यतरस्याम् अद्वन्द्वे इति त्रिपदं सूत्रम् येभ्यः इत्युक्ते उपकादिभ्यः उपकादिगणः उपकादिगणे उपकादिगणे द्वित्राः शब्दाः भवन्ति तत्र उपकलमक इति शब्दः अस्ति भ्रष्टकपिष्ठल इति शब्दः अस्ति एवं द्वित्रिशब्दाः तत्र सन्ति उपकलमक इति उच्चारणे कष्टं भवति उपकलमक पुनः भ्रष्टकपिष्ठल पुनः एवम् अन्ये शब्दाः भवन्ति तर्हि एतेषां किं भवति येभ्यः गोत्रप्रत्ययस्य बहुत्वे लुक् विकल्पेन स्यात् लुक् वा स्यात् विकल्पेन स्यात् द्वन्द्वे च अद्वन्द्वे च उभयत्रापि द्वन्द्वेपि अद्वन्द्वेपि अर्थात् एतस्य समासात् पूर्वमपि तेन कारणेन तत्र पश्यतु औपकायनाश्च लामकायनाश्च तत्र अस्ति
उपकशब्दः उपकशब्दस्य गोत्रापत्यम् औपकायनः फक् प्रत्ययः नडादिभ्यः फक् इति फक् प्रत्ययः तर्हि उपकोः गोत्रापत्यम् औपकायनः लामकस्य गोत्रापत्यं लामकायनः तेषां बहुवचने औपकायनाः च लामकायनाः च इति स्थिते किं भवति तस्य फक् प्रत्ययस्य लुक्लोपः भवति अनेन सूत्रेण उपकादिभ्यो अन्यतरस्याम् अद्वन्द्वे इति सूत्रेण तस्य फक् प्रत्ययस्य लुक्लोपः भवति लुक्लोपः भवति चेत् किं भवति तत्र तत्र किं भवति उपकलमकाः इति रूपं भवति उपकलमकाः अर्थात् पूर्वरूपं भवति प्रत्ययस्य लोपः भवति चेत् निमित्तापाये नैमित्तिके सर्वं गच्छति तर्हि उपकलमकाः इति बहुवचनम् इत्युक्ते औपकायन लामकायन इति शब्दस्य किं भवति बहुवचने उपकलमकाः इति एकं रूपं भवति लुक्लोपः भवति चेत् विकल्पेन लुक् अस्ति तर्हि तत्र वैकल्पिक लुक् यदि लुक् अभावे लुक्लोपाभावे किं रूपं भवति औपकायन लामकायनाः इति रूपं भवति विकल्पेन लुक् भवति चेत् तत्र किं भवति रूपम् औपकायन लामकायनाः इति रूपद्वयं लुक्लोपः भवति चेत् उपकलमकाः लुक्लोपः नास्ति चेत् औपकायन लामकायनाः इति भवति एवमेवं तस्मिन् गणे अन्यः शब्दः भ्राष्ट्रककपिष्ठलाः भ्राष्ट्रकी कापिष्ठलयः इति अस्ति रूपद्वयम् भ्रष्टकशब्दात् तस्य गोत्रापत्यम् इत्यर्थे भ्राष्ट्रकी इति शब्दः कपिष्ठलशब्दात् कापिष्ठली इति शब्दः इति शब्दद्वयम् तर्हि तत्रापि एवमेव अस्ति किं भवति भ्राष्ट्रककपिष्ठलाः इति लुक्लोपः भवति चेत् किं भवति भ्राष्ट्रककपिष्ठलाः इति रूपं भवति कारणम् अत इञ् अस्ति इञ् प्रत्ययः अस्ति तत्र इञ् प्रत्ययान्तशब्दः भ्राष्ट्रक शब्दस्य गोत्रापत्यम् इत्यर्थे इञ् प्रत्ययः भूत्वा किं भवति भ्राष्ट्रकी इति रूपमस्ति कपिष्ठलशब्दात् कपिष्ठली इति शब्दः कपिष्ठली कापिष्ठली इति भवति कापिष्ठली इञ् तर्हि शब्दद्वयमपि इञ् प्रत्ययान्तशब्दद्वयं तस्य द्वयोः अपि इञ् प्रत्ययस्य बहुवचने लोपः भवति लुक् लोपः भवति तर्हि किं रूपं भवति भ्राष्ट्रकपिष्ठलाः इति रूपं भवति भ्राष्ट्रकपिष्ठलाः इति रूपं भवति यदि लुक् लोपः न भवति तर्हि किं भवति भ्राष्ट्रकी कापिष्ठलयः इति रूपं भवति बहुवचने भ्राष्ट्रकी कापिष्ठली इति भवति तस्य कापिष्ठलिः कापिष्ठली कापिष्ठलयः इति मुनिशब्द इव भ्राष्ट्रकी कापिष्ठली बहुवचने भ्राष्ट्रकी कापिष्ठलयः इति बहुवचने इञ् प्रत्ययस्य लोपाभावे इञ् प्रत्ययस्य लोपे भ्राष्ट्रककपिष्ठलाः इति रूपम् इति एवं रूपद्वयं भवति अग्रे गच्छामः वा
उपकाः इति अस्ति उपकाः तत्र कथमस्ति उपकाः यद् अर्थात् औपकायनः इति शब्दः औपका द्वन्द्वे च अद्वन्द्वे च इति उक्तं सूत्रे यत्र द्वन्द्वसमासः भवति तत्रापि बहुत्वविवक्षायां लुक्लोपः भवति यत्र एतेषां शब्दानां द्वन्द्व नास्ति द्वन्द्वसमासः व्यस्तः भवति तत्रापि किं भवति अस्य गोत्रापत्यप्रत्ययस्य लुक्लोपः विकल्पेन भवति इति आशयः तेन एतद् व्यस्तरूपं स्वीकुर्मः इदानीं यदा उपकायनः इति केवलं स्वीकुर्मः तत्रापि एवं भवति औपकायनः इत्यत्रापि किं भवति विकल्पेन लुक्लोपे उपकाः इति रूपं भवति सिद्धरूपं कथं भवति औपकायनः औपकायनौ उपकाः एवं भवति औपकायनः औपकायनौ उपकाः इति भवति एकम् अपरमपि अस्ति औपकायनः औपकायनौ औपकायनाः इत्यपि रूपं भवति अर्थात् वैकल्पिकलोपः एषः एवमेव लमकः एवं लमकायनः इत्यपि भवति लमकाः इत्यपि भवन्ति लमकायनाः लमकाः लमकः लमकौ लमकाः यदि लुक्लोपः भवति चेत् लमकौ लमकायन लमकायनौ लमकाः लुक्लोपः भवति चेत् लुक्लोपः न भवति चेत् लमकायनः लमकायनौ लमकायनाः इति भवति केवलं बहुवचने रूपद्वयं भवति बहुवचने रूपद्वयं भवति इत्संज्ञा लुक्लोपे लमकाः लुक्लोपाभावे लमकाय किमस्ति लमकायनाः लमकायनाः एवम् अग्रिमं सूत्रम् आगस्त्यकौण्डिन्ययोरगस्तिकुण्डिनच् सूत्रं किमस्ति आगस्त्यकौण्डिन्ययोरगस्तिकुण्डिनच् इति सूत्रम् आगस्त्यकौण्डिन्ययोः आगस्त्य शब्दः एतयोः किम् आगस्त्याः आगस्त्यः आगस्त्य शब्दः कौण्डिन्य शब्दः एतयोः अवयवस्य गोत्रप्रत्ययस्य अणः यनश्च बहुषु लुक् स्यात् इति एकः भागः एकः भागः सः अर्थात् किमस्ति आगस्त्य तत्र आगस्त्य कौण्डिन्ययोः अगस्तिकुण्डिनच् इति द्विपदं सूत्रम् तत्र आदेशः अस्ति अगस्ति इति आदेशः कुण्डिनच् इति आदेशः चकारः इत्यस्ति तत्र कुण्डिन इति अवशिष्यते चित् अस्ति तत् स्वरनिमित्तमस्ति चितः इति पूर्वमपि अहम् उक्तवान् चितः इति स्वरविधायकं सूत्रमस्ति तस्य कृते चकारः तत्र दत्तः अस्ति चित् अस्ति सः शब्दः चकारः इति भवति स्वरविधिनिमित्तमस्ति तर्हि आगस्त्य कौण्डिन्ययोः अवयवस्य गोत्रप्रत्ययस्य अणः यनश्च अण्णप्रत्ययः अस्ति यञ्प्रत्ययः अस्ति कारणम् अगस्त्य शब्दात् गोत्रापत्यम् इत्यर्थे यण्णप्रत्ययः अनन्तरम् अपरशब्दः कौण्डिन्यशब्दात् यञ्प्रत्ययः अस्ति कौण्डिन्यशब्दः यञ्प्रत्ययान्तः आगस्त्यशब्दः अण्णप्रत्ययान्तः अगस्ति तस्य गोत्रापत्यम् इत्यर्थे अण्ण तर्हि आगस्त्य इति शब्दः आगस्त्यः इति एकवचनम् अवशिष्टस्य प्रकृतिभागस्य यथासंख्यम् अगस्ति कुण्डिनच् एतौ आदेशौ स्तः अर्थात् प्रत्ययस्य लोपः तु भवति लुक् लोपः भवति बहुवचने तर्हि अवशिष्यते यः भागः
तत्र प्रकृतिभागः अवशिष्यते। तस्य प्रकृतिभागस्य तत्र किं भवति, एकत्र प्रथमशब्दस्य अगस्ति इति आदेशः भवति, द्वितीयशब्दस्य कौण्डिन्यशब्दस्य कुण्डिनच् इति आदेशः भवति। कुण्डिनच् मध्ये चकारः इति कुण्डिन इति आदेशः भवति। एतौ आदेशौ स्तः बहुवचने। तर्हि आगस्त्य शब्दः, अगस्त्य शब्दः, अगस्त्य शब्दः तस्मात् किं भवति, अगस्त्य शब्द अगस्त्यस्य गोत्रापत्यानि इति अस्ति। अगस्त्यस्य गोत्रापत्यानि इति आगस्त्यः। तर्हि आगस्त्यः आगस्त्यौ बहुवचनविषयः इदानीं चिन्ताविषयः। तर्हि तत्र प्रातिपदिकमस्ति आगस्त्य, क्षम्यताम् अगस्त्य, अगस्त्य अण जस्, अगस्त्य शब्दः मूलस् प्रातिपदिकं, तस्मात् अण् प्रत्ययः गोत्रापत्यार्थे, तदनन्तरं जस् बहुवचनार्थे। अगस्त्य अण् जस्, अण् इति गोत्रापत्यं प्रत्ययः। तर्हि अनेन सूत्रेण बहुवचनं विवक्षा अस्ति अत्र। अनेन सूत्रेण किं भवति, अनेन सूत्रेण अण् प्रत्ययस्य लुक् लोपः भवति। तर्हि किम् अवशिष्यते, अगस्त्य जस्। इदानीं प्रकृतिभागः अस्ति अगस्त्य, प्रकृतिभागः, तस्य किं भवति इति अगस्ति इति आदेशः भवति। तर्हि किं भवति, अगस्ति इति आदेशः भवति चेत् अगस्ति जस्, अगस्ति जस्, अगस्तयः इति रूपं भवति, अगस्तयः इति रूपं भवति। अर्थात् तत्र विभक्तिकार्याणि भवन्ति। अगस्ति अस्, अगस्ति जस्, अगस्ति अस्, तत्र गुणः भवति अगस्ते अस् मुनयः इव, अगस्तयः इति रूपम्। तर्हि प्रक्रिया, तर्हि सिद्धरूपं कथं भवति इति पश्यतु। आगस्त्यः आगस्त्यौ अगस्तयः इति सिद्धरूपं भवति। एकवचनं किं भवति, अगस्त्यस्य गोत्रापत्यम् आगस्त्यः, अगस्त्यस्य गोत्रापत्ये आगस्त्यौ, अगस्त्यस्य गोत्रापत्यानि अगस्तयः। एवमेवं कुण्डिनाः इति शब्दः, कुण्डिनाः, कुण्डिनाः इत्यत्र पश्यतु, मूलशब्दः किमस्ति, कौण्डिन्य। कौण्डिन्य कौण्डिन्य शब्दः यञ् प्रत्ययान्तः, गोत्रापत्यम् इत्यर्थे कौण्डिन्य इति शब्दः। इत्युक्ते किं भवति, तत्र कौण्डिन्य कुण्डिन आदेशः भवति। तत्र कौण्डिन्य इत्यस्य स्थाने किं भवति, कुण्डिन इति आदेशः, कुण्डिनच् चकारः इति भवति। तर्हि कुण्डिन किं भवति, कुण्डिन इति कौण्डिन्यशब्दः यजन्तशब्दः, यजन्तशब्दः कुण्डिन इति शब्दात् यजन्तशब्दः कौण्डिन्य, कौण्डिन्यः कौण्डिन्यौ इति भवति। अत्र तु पुनः किं भवति, कुण्डिनाः इति भवति। कुण्डिन प्लस् जस्, कौण्डिन्यस्य पौत्रादि कुण्डिनाः इति भवति। तत्र एतावत्पर्यन्तम् उक्त्वा
तद् प्रासङ्गिकप्रकरणं लुक्लोपः इति प्रासङ्गिकप्रकरणं चलति स्म। तत् प्रासङ्गिकप्रकरणम् अत्र इदानीं समाप्तं। प्रासङ्गिकप्रकरणं समाप्य पुनः अग्रे गच्छति। प्रकृतं च तत्र आरभते पुनः। तत्र अग्रिमं सूत्रमस्ति राजश्वशुराद्यत्। राजश्वशुराद्यत् राजश्वशुराद् यत् इति द्विपदं सूत्रम्। राजश्वशुराद् यत् इति द्विपदं सूत्रम्। यत् प्रत्ययविधायकं सूत्रम्। यत् प्रत्ययविधायकं सूत्रं तत्र तस्मात् शब्दात् तत्र राजन् शब्दात् श्वशुर शब्दात् च यत् प्रत्ययः भवति। राजन् शब्दात् राजश्वशुराद् इत्युक्ते राजन् इति शब्दात् अनन्तरं कुतः राजन् शब्दात् श्वशुर शब्दात्। राजन् शब्दात् श्वशुर शब्दात् च अपत्ये यत् प्रत्ययः स्यात् इत्यर्थः। क्रमेण किं भवति? राजन् शब्दात् अण् भवितुमर्हति, तस्य अत्र अपवादः। अनन्तरं श्वशुर शब्दात् इञ् भवितुमर्हति, तस्य अपवादः। तदेव क्रमेण अणिञोरपवादः इति उक्तं। क्रमेण अणिञोरपवादः इति। राज्ञः जातावेवेति वाच्यम् इति एकं वार्तिकमपि अस्ति। अर्थात् जाति अथवा समुदायवाच्या चेत्, अर्थात् राज्ञन् शब्दः यदि तत्र जाति अथवा समुदायवाच्या अस्ति चेत् अपत्यार्थे यत् प्रत्ययः भवति इति वार्तिककारः तस्य अर्थस्य मर्यादां करोति। तत्र किं वदति? राजन् शब्दात् जात्यर्थे यत् प्रत्ययः भवति इति तस्य आशयः। अर्थात् क्षत्रियः राजा, तस्य पत्नी अपि क्षत्रिया, तर्हि तयोः जातः क्षत्रियः सन्तानं तस्य भवति, प्रतीतिः भवति तत्र, अन्यत् नास्ति। राज्ञः भवः इति तथा नास्ति। राज्ञः